प्राप्तव्यमार्थम् लभते मनुष्यः प्राप्तव्यमार्थम् लभते मनुष्यः दैवोपितं ध्वंस ईतुं न शक्तः दैवोपितं ध्वंस ईतुं न शक्तः तस्मन्न शोचामि न च विस्मयो मे तस्मन्न शोचामि न च विस्मयो मे यदस्मदीयम् न हि तत्परेषां यदस्मदीयम् न हि तत्परेषां श्लोकोऽयम् अस्मान् एकेन एव पदेन सम्पूर्णं जीवनं भगवन्मयं भवतु, सम्पूर्णं जीवनं निश्चिन्तं भवतु, यतो हि परमात्मा कुत्रापि न गतः। परमात्मनः जगदाधारस्य कृपया सर्वं चलति। अस्माकं जीवनम् अस्मद्भाग्यानुरूपम्। अस्मज्जीवने अस्मद्भाग्ये यल्लिखितं यस्मिन् देशे यदा स्थाने यद्दिने यन्मुहूर्तके हानिः लाभः यशः मृत्युः तत्तथैव न संशयः। तर्हि किमर्थं वयं पापाचरणं कुर्मः? किमर्थं वयं तथा जीवनं यापयामः येन यापितेन जीवनेन वयं चिन्तितः भवेम? अस्माभिः कदापि तादृशं जीवनं न यापनीयम्। यतो हि मनुष्यः प्राप्तव्यम् अर्थं प्राप्नोति एव, यतो हि यत् प्रापणीयं तत्तेन यथा लिखितं यथा अवसरं यथा समयं यथा प्रसङ्गं यथा विभवं च प्रापणीयमेव भवति। यदि न लिखितं तर्हि तस्य तु वार्ता एव न। अतः प्रथमं चरणं कथयति प्राप्तव्यमार्थं लभते मनुष्यः दैवोपितं ध्वंस दैवः भाग्यं तत्र परिवर्तनं कर्तुं भाग्येनापि न शक्यते, यतोहि तल्लिखितं तद्भाग्याधीनमेव। अतः भाग्यलिखितम् इति कृत्वा भाग्येन परिवर्तनं कर्तुं न शक्यते इति देवोपितं ध्वंस देवः इत्यर्थे कृते सति परमात्मापि त्वं ध्वंसयितुं न शक्तः इति अत्र अतिशयोक्तिः कवेः, किन्तु भाग्याधीनमस्ति, भगवान् तथा न करोति। अन्यथा तस्य भाग्याधीनं यत् तत् परिवर्तितं भवेत्। अतः अत्र कविः उत्कृष्टे चरित्रे उत्कृष्टे कार्ये उत्कृष्टायां साधनायां सत्यां तपश्चर्यां सत्यां कर्तुम् अकर्तुम् अन्यथा कर्तुम्
सक्तः भगवान् सः विचारयति करोति च भवन्ति भव्येषु हि पक्षपातः. किन्तु अत्र एषा चर्चा एषः विषयः अतिविस्तृतः भवेत्. अतः कवेः यत् कथनं कवेः कथनाशयः तदयमस्ति यत् भाग्यं यत् तदेव प्राप्नोति भाग्यानुरूपमेव प्राप्नोति यतोहि प्राप्तव्यं तत् प्राप्नोत्येव. अतैव कविः कथयति तस्मन्न शोचामि नाहं विचारयामि न च विस्मयः. ओ तेन तत् प्राप्तं तस्य तु योग्यता नास्ति मम तु योग्यता अस्ति मया न प्राप्तं तत्र नास्ति विस्मयः न च चिन्ता. अथवा मया किं प्राप्तं मम तु योग्यता एव न किमपि न तेन न प्राप्तं सापि न. सर्वत्र प्रापणीयं प्राप्नोति. अरक्षितं तिष्ठति दिष्टरक्षितं सुरक्षितं दैवहतं विनश्यति. अत्र बहु विचारणीयमस्ति. यदि जीवितव्यम् इति अस्ति चेत् तर्हि जीवत्यनाथोऽपि वने विसर्जितः मरणं लिखितं नास्ति चेत् कृतप्रयत्नोऽपि गृहे न जीवति. अतः यत् प्राप्तव्यं तम् एव प्राप्नोति. अतः कविः कथयति तस्मन्न शोचामि न च विस्मयो मे मम विस्मयः न यदस्मदीयं न हि तत्परेषां. किन्तु एकेन चक्रेण रथस्य गतिः न भवति. तद्वत् यदस्मदीयं यन्मम भाग्ये तत्परेषां भवितुं न शक्नोति इति कृत्वा अस्माभिः प्रयत्नशीलेन न भाव्यम् इति न. आयुः कर्म च वित्तञ्च विद्या निधनमेव च पञ्चैतान्यपि सृज्यन्ते गर्भस्थस्यैव देहिनः इति कृत्वा अस्माभिः तन्न चिन्तनीयं यथावसरं यत्सर्वं तत्तदनुरूपं भवत्येव खलु मया प्रयत्नशीलेन न भाव्यम् इति न. प्रयत्नस्तु सर्वथा कार्यः. अत्र पुरुषकारः अपि सदा सर्वदा चिन्त्यः.